विद्वान् पुरुषशतस्रः विद्वान् भवति मन्त्रायणाय विद्यते शास्त्रशीलं देवं विद्वाक्षं विश्वजं भुवं विश्वं नारायणं देवमक्षरं परमं पदं विश्वं परमं नित्यं विश्वं नारायणं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति विद्युत्सात्मैश्वरं शाश्वतं शिवमक्षरं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरोक्षोऽन्तरात्मा नारायणः परः नारायणपरं ब्रह्मदत्तं नारायणः परः नारायणपरोक्षाताध्यानं नारायणः परः जगत्सर्वं दृश्यते श्रूयते वा जगत्सर्वं व्याप्य नारायणस्थितः समुद्रेन्द्रं विश्वशम्भवं ब्रह्मलोकप्रतिराजगं हृदयं व्याप्य प्रमुखं नित्यापि तस्यान्तेनाभ्यामुपरितिष्ठति ज्वालमालाकुलं भाति विश्वस्यायुधं महदेवं शिलाभिस्कुलं पत्याकोशसन्निभं तस्यां देवविरगं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाद्भिर्विश्वतो मुखः रश्मयस्तस्य सन्तता तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि
भास्कराय विद्महे महच्युतिकराय धीमहि आदित्यः प्रचोदयात् वैश्वानराय विद्महे लालीलाय धीमहि अग्निः प्रचोदयात् कात्यायनाय विद्महे पुण्यकुमार धीमहि दुर्गिः प्रचोदयात् सान्द्रपरमादेवी ऋतमूला सदाङ्कुरा हरतु मे पापं दूर्वादस्वघ्ननाशिनी कान्दात् पुरुषपुरुषपुरी एकानो दूर्वे कदनु सहस्रेण शरेणतः व्यासरेण प्रतमेतु दाक्रेण विरोहसि स्यास्ते देवीष्टमे विधेम हविषावयम् अश्वक्रान्ते रथक्रान्ते विष्णुक्रान्ते वसुन्धरा हरिष्यामि रक्षस्व मां भवे भवे यातरे दुरेतुनराम सोममराति यदोनिदः तुरेदः हरिषदुर्गानिश्राकाले प्रसन्नं दुरिताग्निः निरन्नान्तप्रसाद्वरन्तीं वैरोचनीं कर्मफलेषु दुष्टाम् दुर्गां देवीं शरणमहं प्रपद्ये सुरसुरसेवनः स्वस्ति भरतु दुःखानि विश्वा स्य पृथ्वी बहुलान उर्वे भवालोकाय प्रलयाय हिन्यो स्वामिना दुर्गा जातवे दुश्चिन्तन्ननामातुरिदातकर्षि अन्येन कृतं मनसा गृणानो स्माकं बोध्यमिता तनूना राजाधिराजाय प्रसज्यसायिने कामकामाय मह्यम् उदयाय विश्रवणाय ॐ तद्ब्रह्मा ॐ तदात्मा सत्यम् ॐ तत्सर्वम् సమర్పయామి చక్రవర్తి ప్రదక్షిణ చేయి పదే పదే సర్వతమహం సుందరం పదే పదే సర్వశుభప్రదాయకం ప్రదక్షిణ